ओम श्री गणेशाय नमः। ओम देवी शैलपुत्र्यै नमः। वंदे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वंदे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वमहि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं। त्रिलोचननी त्वमहि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं। चराचरेश्वरी त्वमहि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्रे प्रणमाम्यहं। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा। वंदे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वंदे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वमहि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं। त्रिलोचननी त्वमहि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं। चराचरेश्वरी त्वमहि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्रे प्रणमाम्यहं। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा। वंदे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता।
नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं। त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्रे प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं। त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्रे प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां
पटाम्बरपरिधानां रत्नकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्रे प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्रे प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी
शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्रे प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्रे प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्रे प्रणमाम्यहम्
ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी। श्रींकारः पातु वदने लावण्या महेश्वरी। हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृता। फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां। पटाम्बरपरिधानां रत्नाकिरीटानामालङ्कारभूषितां। प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां। कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी। शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वं हि परमानन्दप्रदीयमान्। सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनीं। मुक्तिभुक्तिदायिनीं शैलपुत्रे प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी। श्रींकारः पातु वदने लावण्या महेश्वरी। हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृता। फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां। पटाम्बरपरिधानां रत्नाकिरीटानामालङ्कारभूषितां। प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां। कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी। शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वं हि परमानन्दप्रदीयमान्। सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनीं। मुक्तिभुक्तिदायिनीं शैलपुत्रे प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी। श्रींकारः पातु वदने लावण्या महेश्वरी। हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृता। फटकार पातु सर्वांगे
सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्रे प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्रे प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः
वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वमहि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वमहि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं चराचरेश्वरी त्वमहि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्रे प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वमहि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वमहि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं चराचरेश्वरी त्वमहि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्रे प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटानामालङ्कारभूषितां
प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनीं शैलपुत्रे प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनीं शैलपुत्रे प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वग्धृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वं हि
परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वधृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वधृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी
ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वग्धृतं फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्रे प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वग्धृतं फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्रे प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वग्धृतं फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा वन्दे वाञ्छितलाभाय
चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटानामालङ्कारभूषितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगमकुचां कमनीयां लावण्यां स्नेमुखीं क्षीणमद्यां नितम्बनीं प्रथमदुर्गा त्वमहि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्रे प्रणमाम्यहं त्रिलोचननी त्वमहि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्रे प्रणमाम्यहं चराचरेश्वरी त्वमहि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्रे प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्या महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वधृतं फटकार पातु सर्वांगे सर्वसिद्धिफलप्रदा।